हरिः ॐ मा सहस्रशीरिका पुरुषः सहस्राक्षः सहस्रपातस्त भूमिगुं सर्वत्स्मृतवात्यधिष्ठद्दशाङ्गुलं मा पुरुष एवेदगुं सर्वं जदभूतं च भाव्यं मा उतामृतत्वस्येषा नो जदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोऽस्यभ्यसवा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत् पुरुषः पादोऽस्येहा भवत्पुनः ततो विघ्वं विक्रामशासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच तपस्याद्भूमिमथो पुरः तस्माद्ज्यात् सर्वहूतः समृगं बृहदाज्यं मा पशुस्तासगरे वायव्या नारण्या ग्राम्याश्च ये तस्माद्ज्या सर्वहूतरिचः सामानि जजिरे छन्दांसि जजिरे तस्माद्यजुस्तस्माद्जायत तस्माद्दस्वा अजायन्त जे केचो भयादतः गावो अजजिरे तस्माच्जात अजावयः तञ्जयम्बरहि कृपौक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखय स जे जत्पुरुखं व्यदधुः कतिधा व्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमोरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य वैश्यः पदव्यां शूद्रो अजायत चन्द्रमा मनसो जातसक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षपुंसेष्णोद्यौः समवर्तत पदव्यां भूमिर्दिशः श्रोत्र तथा लोकान् अकल्पयन्न चत्पुरुखेण हविखा देवाज्यमतन्वत वसन्तोऽस्यासीदाज्यङ्ग्रीक्मैद्मः सर्दविः सप्तास्यासन् परिधय श्रीः सप्त समिधः कृताः देवा जद्यन्तन्वाना अवदनन् पुरुखं पशुं मा जज्येन जयजन्त देवास्तानि धर्माणि प्रथमान्या सन्न तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः।